आदय वयम आयुर्वेद अवतरणम इति विषयम आद्यामहे कथ आयुर्वेद देवताभ्य ऋषिभ्य मानवजात अवतीर्णः इति वयम संक्षेपेण ज्ञास्यामः. मित्राणि अद्य वयम् आयुर्वेदस्य अवतरणक्रमं संक्षेपेण ज्ञातुमिच्छामि. साधु तस्य उत्पत्ति परंपरा च सर्वथं रोचकं विषयम्. प्रथमतः आयुर्वेद को अवतरितवान्. प्रजाशान्त्यार्थम् आरोग्यविद्यम् उपदिष्टवान्. कं शिष्यं कृतवान्. प्रजापतिं दक्षं सृष्टे कल्याणार्थं तस्मै आयुर्वेद उपदिष्टवान्. दक्षः अपि कम् उपदेशं दत्तवान् वा? कुमारभ्य नासत्यदत्राभ्य देवदेवेभ्य आयुर्वेद उपदायत्. अश्विनौकं शिक्षा दत्तवन्तौ. इंद्राय देवानां रक्षणार्थं इंद्रस्य चिकित्सा ज्ञानम् अत्यावश्यकम् आसीत्. इंद्रः मानवान् प्रति आयुर्वेदं कथं ज्ञापितवान्. ऋषयः विशेषतः भारद्वाज रोगपीडितलोकस्य कृते इन्द्रे प्रति उपसृत्य विद्यां याचितवान्. तदा इन्द्र भारद्वाजे उपदिष्टवान्. भारद्वाज कस्य गुरु अभवत्. भारद्वाजः अत्रेय पुनर्वसु गुरु अभवत्. स मानवचिकित्सायां मुख्याचार्य अभवत्. अत्रेयस्य प्रमुखशिष्यकः अग्निवेशः स आत्रेय उपदेश संगृहीत्वा अग्निवेशतन्त्र नाम प्रथम विस्तृतग्रन्थ रचनामयः. ब्रह्मास्मृत्वा आयुष्वेद प्रजापतिम् अजिग्रहत सो अश्विनौ तो सहस्रांश सो अत्रिपुत्रादिकानुनि ते अग्निवेशादिकांस्ते तु पृथक्तन्त्राणि ते निरे. आयुर्वेदस्य अवतरणक्रमः ब्रह्मा दक्ष प्रजापति अश्विनौ इंद्र भारद्वाज आत्रेय अग्निवेश इति स्पष्टः. एवं आयुर्वेद दैवी विद्या मानवहिताय अवतरितः.